किरीटमणिमेखलवज्रकाया भोगीन्द्रभोगमणिराजितरुद्ररूपा कोदण्डरामपदसेवनमग्नमूर्ते श्री आञ्जनेय मम देहि करावलम्बं ब्रह्मेन्द्ररुद्रमरुदर्कवरैर्विभाषा भक्तार्तिभञ्जनदया कररामदासा संसारघोरदहने चरतो जितारे श्री आञ्जनेय मम देहि करावलम्बं संसारकूपसुविशालमगाधमूलं सम्प्राप्य दुःख विषसर्पविनष्टमूर्ते आर्तस्य देवकृपया परिपालितस्य श्रीयाञ्जनेय मम देहि करावलम्बम् संसारघोरविषसर्पभयोग्रदंष्ट्रा भीतस्य दुष्टमतिदैत्यभयङ्करेणा प्राणप्रयाणभवभीतिसमाकुलस्य श्री आञ्जनेय मम देहि करावलम्बं संसारकूपमतिमज्जनमोहितस्य भूजानिखेदपरिहारपरावतार लङ्काधिराज्यपरिपालननाशहेतो श्री आञ्जनेय मम देहि करावलम्बम् एकेन खड्गमपरेण करेण शूलम् आदित्यरुद्रवरुणादिनुतप्रभाव वाराहरामनरसिंहशिवादिरूपा श्री आञ्जनेय मम देहि करावलम्बम् श्री आञ्जनेय विभवे करुणाकराय पत्रयोपशमनाय भवौषधाय तृष्णादिवृच्छिकजलाग्निपिशाच रोगा क्लेशव्ययाय हरये गुरवे नमस्ते बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगता अजार्यं वाक्पटुत्वं च हनुमत्स्मरणाद्भवे जयत्युतिबलो रामा लक्ष्मणश्च महाबला राजा जयति सुग्रीवो राघवेणाभिपातिता दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजा न रावणसहस्रं मे युद्धे प्रतिफलं भवेत् शिलाभिस्तु प्रहरत पादमैश्च सहस्रः अर्धयित्वा पुरीलङ्कामभिवात्स च मैथिलीं समृद्धार्धो गमिष्यामि मिषताम् सर्वरक्षसां रामस्कन्दं हनूमन्तं वैनतेयं वृकोदरं शयनेषु पठे नित्यम् दुःस्वप्नं तस्य नश्यति शयनेषु पटे नित्यं दुःस्वप्नं तस्य नश्यति किरीटमणिमेखलवज्रकाय भोगीन्द्रभोगमणिराजितरुद्ररूपा कोदण्डरामपदसेवनमग्नमूर्ते श्री आञ्जनेय मम देहि करावलम्बं ब्रह्मेन्द्ररुद्रमरुदर्कवरैर्विभाषा भक्तार्तिभञ्जनदया कररामदासा संसार घोरदहने च श्री आञ्जनेय मम देहि करावलम्ब संसारकूपसुविशालमगाधमूलं सम्प्राप्य दुःख विषसर्प विनष्टमूर्ते आर्तस्य देवकृपया परिपालितस्य श्रीयाञ्जनेय मम देहि करावलम्बम् संसारघोरविषसर्पभयोग्रदंष्ट्रा भीतस्य दुष्टमतिदैत्यभयङ्करेणा प्राणप्रयाणभवभीतिसमाकुलस्य श्री आञ्जनेय मम देहि करावलम्बम् संसारकूपमतिमज्जनमोहितस्य भूजानिखेदपरिहारपरावतार लङ्काधिराज्यपरिपालननाशहेतो श्री आञ्जनेय मम देहि करावलम्बम् एकेन खड्गमपरेण करेण शूलम् आदित्यरुद्रवरुणादिनुतप्रभाव वाराहरामनरसिंहशिवादिरूपा श्री आञ्जनेय मम देहि करावलम्बम् श्री आञ्जनेय विभवे करुणाकराय पत्रयोपशमनाय भवौषधाय तृष्णादिवृच्छिकजलाग्निपिशाच रोगा क्लेशव्ययाय हरये गुरवे नमस्ते बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगता अजार्यं वाक्पटुत्वं च हनुमत्स्मरणाद्भवे जयत्युतिबलो राम लक्ष्मणश्च महाबला राजा जयति सुग्रीवो रागवेणाभिपातिता दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजा न रावणसहस्रं मे युद्धे प्रतिफलं भवेत् शिलाभिस्तु प्रहरत पादमैश्च सहस्रः अर्धयित्वा पुरीलङ्कामभिवात्स च मैथिलीं संवृद्धार्धो गमिष्यामि मिषताम् सर्वरक्षसां रामस्कन्दं हनूमन्तं वैनतेयं वृकोदरं शयनेषु पठे नित्यम् दुःस्वप्नं तस्य नश्यति शयनेषु पटे नित्यं दुःस्वप्नं तस्य नश्यति किरीटमणिमेखलवज्रकाया भोगीन्द्रभोगमणिराजितरुद्ररूपा कोदण्डरामपदसेवनमग्नमूर्ते श्री आञ्जनेय मम देहि करावलम्बं ब्रह्मेन्द्ररुद्रमरुदर्कवरैर्विभाषा भक्तार्तिभञ्जनदया कररामदासा संसारघोरदहने चरतो जितारे श्री आञ्जनेय मम देहि करावलम्बं संसारकूपसुविशालमगाधमूलं सम्प्राप्य दुःख विषसर्प विनष्टमूर्ते आर्तस्य देवकृपया परिपालितस्य श्रीयाञ्जनेय मम देहि करावलम्बम् संसारघोरविषसर्पभयोग्रदंष्ट्रा भीतस्य दुष्टमतिदैत्यभयङ्करेणा प्राणप्रयाणभवभीतिसमाकुलस्य श्री आञ्जनेय मम देहि करावलम्बं संसारकूपमतिमज्जनमोहितस्य भूजानिखेदपरिहारपरावतार लङ्काधिराज्यपरिपालननाशहेतो श्री आञ्जनेय मम देहि करावलम्बम् एकेन खड्गमपरेण करेण शूलम् आदित्यरुद्रवरुणादिनुतप्रभाव वाराहरामनरसिंहशिवादिरूपा श्री आञ्जनेय मम देहि करावलम्बम् श्री आञ्जनेय विभवे करुणाकराय तापत्रयोपशमनाय भवौषधाय तृष्णादिवृच्छिकजलाग्निपिशाच रोगा क्लेशव्ययाय हरये गुरवे नमस्ते बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगता अजां वाक्पटुत्वं च हनुमत्स्मरणाद्भवे जयत्युतिबलो राम लक्ष्मणश्च महाबला राजा जयति सुग्रीवो रागवेणाभिपातिता दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मज न रावणसहस्रं मे युद्धे प्रतिफलं भवेत् शिलाभिस्तु प्रहरत पादमैश्च सहस्रः पुरी पुरीलङ्कामभिवात्स च मैथिलीं संवृद्धार्धो गमिष्यामि मिषताम् सर्वरक्षसां रामस्कन्दं हनूमन्तं वैनतेयं वृकोदरं शयनेषु पठे नित्यम् दुःस्वप्नं तस्य नश्यति शयनेषु पटे नित्यं दुःस्वप्नं तस्य नश्यति श्रीमत्किरीटमणिमेखलवज्रकाया भोगीन्द्रभोगमणिराजितरुद्ररूपा कोदण्डरामपदसेवनमग्नमूर्ते श्री आञ्जनेय मम देहि करावलम्बं ब्रह्मेन्द्ररुद्रमरुदर्कवरैर्विभाषा भक्तार्तिभञ्जनदया कररामदासा संसारघोरदहने च जितारे श्री आञ्जनेय मम देहि करावलम्बं संसारकूपसुविशालमगाधमूलं सम्प्राप्य दुःख विषसर्पविनष्टमूर्ते आर्तस्य देवकृपया परिपालितस्य श्रीयाञ्जनेय मम देहि करावलम्बम् संसारघोरविषसर्पभयोग्रदंष्ट्रा भीतस्य दुष्टमतिदैत्यभयङ्करेणा प्राणप्रयाणभवभीतिसमाकुलस्य श्री आञ्जनेय मम देहि करावलम्बम् संसारकूपमतिमज्जनमोहितस्य भूजानिखेदपरिहारपरावतार लङ्काधिराज्यपरिपालननाशहेतो श्री आञ्जनेय मम देहि करावलम्बम् एकेन खड्गमपरेण करेण शूलम् आदित्यरुद्रवरुणादिनुतप्रभाव वाराहरामनरसिंहशिवादिरूपा श्री आञ्जनेय मम देहि करावलम्बम् श्री आञ्जनेय विभवे करुणाकराय पत्रयोपशमनाय भवौषधाय तृष्णादिवृच्छिकजलाग्निपिशाच रोगा क्लेशव्ययाय हरये गुरवे नमस्ते बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगता ्यं वाक्पटुत्वं च हनुमत्स्मरणाद्भवे जयत्युतिबलो रामा लक्ष्मणश्च महाबला राजा जयति सुग्रीवो रागवेणाभिपातिता दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणा हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजा न रावणसहस्रं मे युद्धे प्रतिफलं भवेत् शिलाभिस्तु प्रहरत पादमैश्च सहस्रः अर्धयित्वा पुरीलङ्कामभिवात्स च मैथिलीं समृद्धार्धो गमिष्यामि मिषताम् सर्वरक्षसां रामस्कन्दं हनूमन्तं वैनतेयं वृकोदरं शयनेषु पठे नित्यम् दुःस्वप्नं तस्य नश्यति शयनेषु पटे नित्यं दुःस्वप्नं तस्य नश्यति